अद्य समग्र देशः पुनः आजादस्य तांडवं दृश्यते। अद्य तु बद्धमानः पुनः बंधने न भविष्ये आजादः आजन्म आजाद भविष्ये। आजादस्य क्रांति अग्रे यदि आजादस्य वृद्ध पित्रोच्युत विभाषा आयाति तदा आजादः स्वभमतुल मुखारः द्विगुल्के तयोर वक्षेपि भेदितुं शक्यते। युग परिवर्तनस्य उजिरं भणस्य नाम आजादः। यदा यदा अहिंसा म्रियते तदा तदा आजादः जायते। अहं ब्रह्मास्मि। वंदे मातरम् वंदे मातरम्।